एवं चतुर्दश जगन्मयताङ्गतस्य पातालमीश तव पादतलं वदन्ति। पादोर्ध्वदेशमपि देवरसातलन्ते गुल्फद्वयं खलु महातलमद्भुतात्मन्। जङ्घे तलातलमथो सुतलं च जानू किञ्चोरुभागयुगलं वितलातले द्वे। क्षोणीतलं जघनमम्बरमङ्गनाभिर्वक्षश्च शक्रनिलयस्तव चक्रपाणे। ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम्। एवं जगन्मयतनो जगताश्रितैरप्यन्यैर्निबद्ध वपुषे भगवन्नमस्ते। त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्दछन्दांसि केशवघनास्तव केशपाशाः। उल्लासि चिल्लियुगलं द्रुहिणस्य गेहं पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे। निःशेषविश्वरचना च कटाक्षमोक्षः कर्णौ दिशोऽश्वियुगलं तव नासिके द्वे। लोभत्रपे च भगवन्नधरोत्तरोष्ठौ तारागणश्च रदनाश्च दंष्ट्रा। मायाविलासहसितं श्वसितं समीरो जिह्वाजलं वचनमीश शकुन्तपङ्क्तिः। सिद्धादयस्वरगणामुखरन्ध्रमग्निर्देवा भुजास्तनयुगं तव धर्मदेवः। पृष्ठं त्वधर्म इह देव मनस्सुधांशु रव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष। कुक्षिः समुद्रनिवहावसनन्तु सन्ध्ये शेफः प्रजापति रसौ वृषणौ च मित्रः। क्षोणीस्थलं मृगगणाः पदयोर्नखास्ते हस्त्युष्ट्रसैन्धवमुखागमनन्तु कालाः। विप्रादिवर्णभवनं वदनाब्जबाहुचारूरुयुग्मचरणं करुणाम्बुधे ते। संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्थिकुलानि शैलाः। नाड्यः सरित्समुदयस्तरवश्च रोमजीयादिदं वपुरनिर्वचनीयमीश। ईदृग्जगन्मय वपुस्तव कर्मभाजां कर्मावसान समये स्मरणीयमाहुः। तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिप नमोऽस्तु निरुन्धिरोगान्।